अस्तु। जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं वाङ्मयममृतं जगत्पिबति। अत्र 89 श्लोकसङ्ख्या तावत्पर्यन्तं जातं खलु। अग्रे इदानीम् अत्र सत्यवान् वदन्नस्ति तस्य पित्रोः विषये सः चिन्तां प्रदर्शयन् अस्ति। इत्युक्ते कदाचित् यदा एषः बहिः गतवान्, आश्रमात् बहिः यदा गतवान्, तदानीं ते कथं भीतौ अथवा दुःखितौ इति विषये सः इत्युक्ते पूर्वं प्रवृत्तां घटनाम् इदानीं स्मरन् अस्ति। अग्रे वदति माता वृद्धा पिता वृद्धः तयोर्दृष्टिरहं किल तौ रात्रौ माम् अपश्यन्तौ काम् अवस्थां गमिष्यतः। इदानीम् अत्र क्लेशः कः इत्युक्ते रात्रिकाले इदानीं वने एव स्थातव्यं, यतोहि तत्र सर्वत्र अन्धकारः अस्ति, तत्र गन्तुं मार्गः न दृश्यते इति कारणेन इदानीं रात्रौ अत्रैव वासं कुर्वः इति सावित्री वदति। तस्य उत्तररूपेण सत्यवान् वदन्नस्ति माता वृद्धा। इदानीम् अद्य रात्रौ वयम् अत्रैव तिष्ठामः चेत्, आवां यदि अत्रैव तिष्ठावः तर्हि तत्र आश्रमे माम् अदृष्ट्वा मम पितरौ चिन्ताकुलौ भवतः। तत्र माता वृद्धा, मम माता वृद्धा अस्ति, पिता अपि वृद्धः, तयोः दृष्टिः अहं किल, अहमेव तयोः दृष्टिः, यतोहि तौ दृष्टिहीनौ, अहमेव तयोः दृष्टिः अस्मि, इत्युक्ते अहमेव तयोः आधारः। तौ रात्रौ माम् अपश्यन्तौ काम् अवस्थां गमिष्यतः। रात्रौ रात्रिकाले तौ माम् अपश्यन्तौ, माम् अदृष्ट्वा काम् अवस्थां गमिष्यतः, कीदृशीं स्थितिं प्राप्नुतः। इत्युक्ते तयोः स्थितिः अतीव शोचनीया भविष्यति, अतः मया आवाभ्यं गन्तव्यम् इति अत्र सत्यवतः चिन्तनं, सत्यवतः अयं भावः। निद्रायाश्चाभ्यसूयामि यस्या हेतोः पिता मम माता च संशयं प्राप्ता मत्कृतेनपकारिणी। इदानीं सत्यवतः निद्रायाः विषये कोपः आगच्छति, यतोहि सः निद्रां कृतवान् इति कारणेन रात्रिः सञ्जाता, इत्युक्ते यत् कार्यार्थं तेन आगतमासीत् तत्र विलम्बः जातः, इदानीं रात्रिरपि सञ्जाता। एतस्य सर्वस्य कारणं किं? निद्रा। तेन निद्रा कृता इति कारणेन एतत् सर्वं सञ्जातम्। अतः निद्रायाश्च अभ्यसूयामि, निद्रायाः विषये अहम् अभ्यसूयामि। अभ्यसूयामि इत्युक्ते कोपं करोमि इति, तस्य विषये अहम् आक्षेपं करोमि, निद्रायाः विषये अहम् आरोपं करोमि, इत्युक्ते निद्रायाः कारणेन एतत् सर्वं जातम्। निद्रायाश्चाभ्यसूयामि यस्या हेतोः पिता मम माता च संशयं प्राप्ता मत्कृते अनपकारिणी। यस्याः हेतोः इत्युक्ते यस्याः निद्रायाः हेतोः, यस्याः हेतोः इत्यत्र पञ्चमी विभक्तिः। तत्र हेत्वर्थे पञ्चमी विभक्तिः, अत्रापि तथा। यस्याः हेतोः मम पिता तथैव मत्कृते अनपकारिणी मम माता च संशयं प्राप्ता। अनपकारिणी इत्युक्ते या कदापि मम अहितं न चिन्तयति तादृशी इति, न अपकारिणी अनपकारिणी इति। अपकारिणी इत्युक्ते या अपकारं करोति तादृशी, इत्युक्ते या अहितं चिन्तयति अथवा या अहितं करोति तादृशी अपकारिणी। किन्तु अत्र अनपकारिणी, मत्कृते अनपकारिणी
इत्युक्ते या सर्वदा मम हितमेव चिन्तयति तादृशी मम माता अपि अत्र संशयं प्राप्ता इत्युक्ते संशयः इत्युक्ते अत्र चिन्ता किमर्थम् एतावत्पर्यन्तं नागतः इति चिन्ताम् इदानीं सापि प्राप्तवती तस्य कारणम् एषा निद्रा एव इति अहञ्च संशयं प्राप्तः कृच्छ्रामापदमास्थितः मातापितृभ्यां हि विना नाहं जीवितुमुत्सहे अहमपि संशयं प्राप्तः इत्युक्ते ममापि अत्र स्थितिः तथा शोचनीया सञ्जाता इत्युक्ते अहमपि सङ्कटग्रस्तः सञ्जातः अहमपि जीवामि वा न वा इति सन्देहः आगतः आसीत् तादृशीं स्थितिम् अहमपि अत्र प्राप्तवान् कृच्छ्राम् आपदम् आस्थितः कृच्छ्रा इत्युक्ते कठिना इत्यर्थः कृच्छ्रम् इत्युक्ते कठिनं कृच्छ्रा इत्युक्ते कठिना कृच्छ्राम् आपदम् इत्युक्ते सङ्कटं समस्याम् इत्युक्ते अतीव कठिनां समस्याम् आस्थितः प्राप्तः अहमपि इत्युक्ते मम जीवः एव अत्र इदानीं संशयग्रस्तः आसीत् अहं जीवामि वा न वा इत्येव संशयग्रस्तम् आसीत् मातापितृभ्यां हि विना नाहं जीवितुमुत्सहे इदानीं तत्र मम मातापितरौ चिन्ताक्रान्तौ अपि च तौ वृद्धौ अहं मां विना तौ जीवितुं न शक्नुतः इति कारणेन इदानीं तौ विना अहमपि जीवितुं न शक्नोमि मातापितृभ्यां हि विना नाहं जीवितुमुत्सहे व्यक्तमाकुलया बुद्ध्या प्रज्ञाचक्षुः पिता मम एकैकमस्यां वेलायां पृच्छत्याश्रमवासिनम् व्यक्तम् इत्युक्ते अवश्यमेव इति डेफिनेट्ली इति निश्चयेन अवश्यमेव आकुलया बुद्ध्या आकुला इत्युक्ते चिन्ताक्रान्ता चिन्ताकुला चिन्ताकुलया बुद्ध्या प्रज्ञाचक्षुः पिता मम प्रज्ञाचक्षुः इत्युक्ते यस्य चक्षुः नास्ति तादृशः प्रज्ञाचक्षुः इत्युच्यते तत्र इदानीं वयम् आधुनिककाले एतादृशानां केषाञ्चन शब्दानां प्रयोगं कुर्मः यदि कश्चित् अन्धः तर्हि वयम् अन्धः इति प्रयोगं न कुर्मः तत्र तत्र आङ्ग्लभाषायामपि डिफरेण्ट्लि एबल् इति एवं वदन्ति खलु अथवा तत्र एवं एतादृशशब्दानां प्रयोगं कुर्वन्ति तत्र महाभारते आमाम् आम् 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 इत्युक्ते तत्र अन्धः इति शब्दस्य प्रयोगम् अकृत्वा तत्र अन्यविधानां शब्दानां प्रयोगं यथा तत्र अत्र इदानीं कुर्मः तद्वदेव तत्र यः दृष्टिशक्तिरहितः तादृशमुद्दिश्य प्रज्ञाचक्षुः इति पदं तत्र महाभारते रामायणे अपि प्रायः प्रयुक्तमिति मन्ये अत्र महाभारते तु बहुधा प्रयुज्यते एवञ्च प्रज्ञाचक्षुः मम पिता एकैकम् अस्यां वेलायां पृच्छति आश्रमवासिनम् इदानीं प्रायः सः एकैकमपि आश्रमवासिनं पृच्छन् स्यात् सत्यवान् कुत्रापि दृष्टो वा सत्यवान् दृष्टो वा तत्र प्रातरेव गतवान् इतोपि नागतवान् इत्येवम् एकैकम् अपि आश्रमवासिनम् अस्यां वेलायां सः पृच्छति इत्युक्ते इदानीं पृच्छन् स्यात् अवश्यमेव इदानीं सः पृच्छन् अस्ति व्यक्तमाकुलया बुद्ध्या प्रज्ञाचक्षुः पिता मम अत्र प्रज्ञाचक्षुः इत्यत्र प्रज्ञा एव चक्षुः यस्य सः प्रज्ञाचक्षुः इति सकारान्तशब्दः भवति एषः प्रज्ञाचक्षुः इति प्रज्ञाचक्षुः प्रज्ञाचक्षुषौ प्रज्ञाचक्षुषः इत्येवम्
रूपाणि। एकैकमस्यां वेलायां पृच्छत्याश्रमवासिनम् नात्मानमनुशोचामि यथाहं पितरं शुभे भर्तारं चाप्यनुगतां मातरं परिदुर्बलाम्। न आत्मानम् अनुशोचामि, मम स्वविषये कापि चिन्ता नास्ति। अनुशोचामि इत्युक्ते चिन्तां करोमि, दुःखम् अनुभवामि इति। न आत्मानम् अनुशोचामि, अहं स्वस्य विषये दुःखं न अनुभवामि अथवा चिन्तामपि न करोमि। यथाहं पितरं शुभे, पितरं यथा अनुशोचामि तथा अहं आत्मानं न अनुशोचामि। पितुः विषये यथा अहं चिन्तां कुर्वन्नस्मि तथा मद्विषये चिन्तां न करोमि। मम इदानीं चिन्ता स्वविषये न, अपि तु पितुः विषये। तथैव भर्तारञ्चाप्यनुगतां मातरं परिदुर्बलाम् अनुशोचामि इत्यनेन अन्वयः। भर्तारम् अनुगतां मातरम् इत्युक्ते पत्युः अनुगमनं या करोति मम माता, तादृशी मम मातरम् अपि पुनः परिदुर्बला। परिदुर्बला इत्युक्ते कृशा अथवा दुर्बला, वार्धक्यकारणेन दौर्बल्यं यस्याः आगतमस्ति तादृशी परिदुर्बला या मम माता अस्ति तादृशी मातरम् अनुशोचामि इत्युक्ते तस्याः विषये चिन्तां करोमि, स्वस्य विषये अहं चिन्तां न कुर्वन्नस्मि इति। मत्कृतेन हितावद्य संतापं परमेष्यतः जीवन्तावनुजीवामि भर्तव्यौ तौ मयेतिह। मत्कृतेन हि तावद्य संतापं परम् एष्यतः। मत्कृतेन, मत्कृतेन इत्युक्ते मम कारणेन, तौ अद्य परं संतापम् एष्यतः। परं संतापम् इत्युक्ते अत्यधिकं दुःखं, परम् इत्युक्ते अधिकम् इति, संतापः इत्युक्ते दुःखम्। तौ अद्य परं संतापम् एष्यतः, अत्यन्तं दुःखं प्राप्नुतः। एष्यति इत्युक्ते गच्छति, गमिष्यति इति। तत्र एति इतः यन्ति इति यत् क्रियापदमस्ति, इण् गतौ इति धातोः रूपाणि एति इतः यन्ति इति, तस्य भविष्यत्काले एष्यति, एष्यतः, एष्यन्ति इति। तदेव तत्र एष्यतः इति तौ द्वौ अतीव दुःखं प्राप्नुतः। जीवन्तावनुशोचामि भर्तव्यौ तौ मयेतिह। जीवन्तौ तौ अनुशोचामि। जीवन्तौ क्षम्यताम्, अनुशोचामि इति मया उक्तं, तदेव तत्र जीवन्तौ अनुशोचामि इत्यस्य कः अर्थः इति अहं तत्र पश्यन्नस्मि। अनुजीवामि, जीवन्तौ अनुजीवामि, क्षम्यताम्। जीवन्तावनुजीवामि भर्तव्यौ तौ मयेतिह। जीवन्तौ तौ अनुजीवामि, तौ द्वौ जीवतः इति कारणेन अहमपि जीवन्नस्मि। जीवन्तौ तौ अनुजीवामि इत्युक्ते जीवन्तौ तौ अनुसृत्य आश्रित्य अहं जीवामि इत्युक्ते तौ जीवतः इति कारणेन अहं जीवामि। भर्तव्यौ तौ मया इतिह, मया तौ भर्तव्यौ, मया तौ पोषणीयौ, भर्तव्यौ इत्युक्ते पोषणीयौ। तयोः प्रियं मे कर्तव्यम् इति जानामि चाप्यहम्। तयोः प्रियं मे कर्तव्यं, मे इत्युक्ते मम इति, तयोः प्रियं मम कर्तव्यम् इति अहं जानामि। अग्रे मार्कण्डेयः वदति, एवमुक्त्वा स धर्मात्मा गुरुभक्तो गुरुप्रियः उच्छ्रित्य बाहू दुःखार्तः सुस्वरं प्ररुरोदः। एवमुक्त्वा स धर्मात्मा गुरुभक्तो गुरुप्रियः। गुरुभक्तः गुरुप्रियः, तत्र गुरुशब्दस्य मातापितरौ इत्यर्थः। गुरुप्रियः अथवा गुरुभक्तः इत्युक्ते मातापित्रोः भक्तः, तयोः प्रियः च।
धर्मात्मा सः। पुनः दुःखार्तः, दुःखेन पीडितः। बाहु उच्छ्रित्य, बाहु उन्नीय, तत्र उच्छ्रित्य उत् श्रयते, उच्छ्रयते इति तत्र क्रियापदं भवति। श्रयते इति यत् क्रियापदम् आश्रयते, संश्रयते इत्यादिषु तदेव उच्छ्रयते इत्यत्रापि। उच्छ्रित्य इत्युक्ते उपरि उन्नीय, हस्तद्वयम् उन्नीय सुस्वरं तरुरोद, स्वरसहितं सशब्दं रोदनं कृतवान् इत्युक्ते उच्चैः रोदनं कृतवान्। उच्चैः यथा शब्दः भवेत् तथा रोदनं कृतवान् इति। सुस्वरं तरुरोदः। ततो ब्रवीत् तथा दृष्ट्वा भर्तारं शोककर्षितं प्रमृज्याश्रूणि नेत्राभ्यां सावित्री धर्मचारिणी। यदि मेऽस्ति तपस्तप्तं यदि दत्तं हुतं यदि श्वश्रूश्वशुरभर्तॄणां मम पुण्यास्तु शर्वरी। ततो ब्रवीत् तथा दृष्ट्वा भर्तारं शोककर्षितं भर्तारं तथा दृष्ट्वा ततः सा अब्रवीत्। शोककर्षितम् इत्युक्ते शोकेन पीडितं, शोकेन प्रहृतं, शोकेन पीडितं भर्तारं दृष्ट्वा, पतिं दृष्ट्वा सा ततः अब्रवीत्। किमिति अथवा किं कृत्वा? प्रमृज्य अश्रूणि नेत्राभ्यां सावित्री धर्मचारिणी। अश्रूणि नेत्राभ्यां प्रमृज्य, अश्रूणि नेत्राभ्याम् अश्रूणि मार्जयित्वा सा धर्मचारिणी सावित्री अब्रवीत्, उक्तवती। किमब्रवीत्? यदि मेऽस्ति तपस्तप्तं यदि दत्तं हुतं यदि। यदि मे तपः तप्तमस्ति, मया यदि तपः तप्तम् इत्युक्ते यदि मया तपः आचरितं, यदि दत्तम् इत्युक्ते यदि मया दानं कृतं, यदि हुतं यदि मया होमः कृतः, तत्र होमे अग्नौ यदि मया आहुतिः दत्ता, विधिवत् मया यदि अग्निः हुतः अथवा अग्नौ यदि मया विधिवत् हुतं होमः कृतः, तर्हि श्वश्रूश्वशुरभर्तॄणां मम पुण्यास्तु शर्वरी। मम श्वश्रूश्वशुरभर्तॄणां, मम श्वश्रुवाः श्वशुरस्य भर्तुः च शर्वरी पुण्या अस्तु। शर्वरी, एषा शर्वरी पुण्या अस्तु इत्युक्ते मङ्गलकरी भवतु। अस्यां रात्रौ कस्यापि, मम श्वश्रुवाः श्वशुरस्य वा भर्तुः वा कस्यापि कोऽपि क्लेशः मा भवतु, सर्वेषामपि मङ्गलम् अस्तु, सर्वेषामपि पुण्यं, एषा रात्रिः पुण्यकरी भवतु सर्वेषाम् इति सा प्रार्थितवती। न स्मराम्युक्तपूर्वं वै स्वैरेष्वप्यनृतां गिरं तेन सत्येन तावद्यध्रियेतां श्वशुरौ मम। न स्मरामि उक्तपूर्वं वै स्वैरेषु अपि अनृतां गिरं। स्वैरेषु इत्युक्ते एवं तत्र हास्यरूपेणापि इति। हास्यरूपेणापि मया कदापि अनृता गीः न उक्ता। अनृतां गिरम् उक्तपूर्वम् अहं न स्मरामि इत्युक्ते कदापि मया अनृतम् इत्युक्ते असत्यम् उक्तम् इति अहं न स्मराम्येव। विनोदार्थमपि अहं कदापि असत्यं नोक्तवान्, असत्यं नोक्तवती, सावित्री वदन्ती अस्ति। विनोदार्थमपि अहं कदापि असत्यं नोक्तवती, हास्यरूपेणापि कदापि नोक्तवती असत्यम्।
तेन सत्येन तावद्य ध्रियेतां श्वशुरौ मम। तेन बलेन, तेन सत्येन इत्युक्ते तस्य प्रभावेण तौ मम श्वशुरौ अद्य ध्रियेतां। ध्रियते इत्युक्ते जीवतः इति। ध्रियते जीवति, ध्रियेतां जीवेतां। तत्र ध्रियते इति वस्तुतः आत्मनेपदिरूपं भवति, किन्तु अत्र ध्रियते इति परस्मैपदिरूपं प्रयुक्तमस्ति। भवतु नाम। अनन्तरं सत्यवान् उवाच कामये दर्शनं पित्रोः याहि सावित्री मा चिरम् अपि नाम गुरुतौ हि पश्येयं प्रीयमाणकौ। कामये दर्शनं पित्रोः याहि सावित्री मा चिरम्। हे सावित्री, पित्रोः दर्शनं कामये, पित्रोः दर्शनं कर्तुमहम् इच्छामि। अतः याहि, याहि इत्युक्ते गच्छ, इत्युक्ते आवां गच्छावः इति। याहि इति अत्र याति इति क्रियापदस्य लोट्लकारे मध्यमपुरुषे एकवचनं याहि इति। मा चिरम्, मा चिरम् इत्युक्ते विलम्बं मा करोतु। अपि नाम गुरुतौ हि पश्येयं प्रीयमाणकौ। प्रीयमाणकौ तौ गुरू अहं पश्येयम्, मया तौ द्रष्टव्यौ। प्रीयमाणकौ इत्युक्ते प्रियौ। तौ अहं द्रष्टुमिच्छामि शीघ्रमेव। अतः याहि इत्युक्ते आवां गच्छाव। पुरा मातुः पितुर्वापि यदि पश्यामि विप्रियं न जीविष्ये वरारोहे सत्येनात्मानमालभे। पुरा मातुः पितुर्वापि यदि पश्यामि विप्रियम्। अहं पूर्वमेव प्रतिज्ञां करोमि। किमिति? यदि मातुः पितुः वा विप्रियं यदि पश्यामि। विप्रियम् इत्युक्ते अहितं। यदि तयोः अहितकरं किञ्चित् यदि अहं पश्यामि तर्हि न जीविष्ये, अहं जीवनं न करोमि। इत्युक्ते अहं जीवितः न तिष्ठामि। वरारोहे, वरारोहे इति तस्याः सम्बोधनम्। वरारोहः इत्युक्ते, आरोहः इत्युक्ते शरीरस्य मध्यभागः। शरीर तत्र आरोहः यस्याः वरः इत्युक्ते सुलक्षणः, तादृशी वरारोहा इति। तस्याः सम्बोधनं वरारोहे इति। पूर्वमपि एतत् पदम् आगतम् इति मन्ये, अत्र अस्मिन् उपाख्याने एव। महाभारते तु बहुत्र आगतम्। एवञ्च न जीविष्ये, सत्येन आत्मानम् आलभे। सत्येन आत्मानम् आलभे इत्युक्ते अहं तत्र आलभते इति अत्र क्रियापदमस्ति। तत्र व्याख्यानानुगुणं तत्र प्रतिज्ञा इत्यर्थः दत्तः अस्ति। शपथं करोमि, प्रतिज्ञां करोमि इति। अस्तु, स एव अर्थः, तमेव अर्थं स्वीकुर्मः। इत्युक्ते मम सत्येन अहं प्रतिज्ञां करोमि इति। यदि मम मातापितरौ न जीवतः तर्हि अहमपि न जीविष्ये। अत्र जीविष्ये इति आत्मनेपदिप्रयोगः कृतः, वस्तुतः जीविष्यामि इति। लौकिकसंस्कृते तु जीविष्यामि इति प्रयोगः, अत्र आत्मनेपदिप्रयोगः कृतः। भवतु।
न जीविष्ये वरारोहे सत्येनात्मानमालभे। यदि धर्मे च ते बुद्धिर्मां माञ्चेज्जीवन्तमिच्छसि मम प्रियं वा कर्तव्यं गच्छावाश्रममन्तिकात्। यदि धर्मे च ते बुद्धिः मां चेत् जीवन्तमिच्छसि। यदि तव धर्मे बुद्धिः अस्ति तथैव मामपि जीवन्तं माम् अपि यदि इच्छसि तर्हि मम प्रियं वा कर्तव्यं गच्छाव आश्रममन्तिकात्। आश्रमस्य समीपं गच्छाव। मम प्रियं वा कर्तव्यं तर्हि इत्युक्ते यदि भवत्याः यदि धर्मे बुद्धिः अस्ति जीवितुमपि यदि भवती इच्छति क्षम्यतां जीवितुम् इच्छति इति न मां जीवितं यदि भवती इच्छति अहं जीवितः स्याम् इति यदि भवती इच्छति तर्हि मम प्रियं भवत्या कर्तव्यम्। किं प्रियम् इत्युक्ते आश्रमसमीपं गच्छाव तावदेव। इदानीं सत्यवतः प्रियं तदेव। इदानीमेव आश्रमसमीपं गन्तव्यम् इति। मार्कण्डेय उवाच सावित्री तत उत्थाय केशान् संयम्य भाविनी पतिमुत्थापयामास बाहुभ्यां परिगृह्य वै। इदानीं सावित्री ततः उत्थाय केशान् संयम्य। केशानां संयमः इत्युक्ते तत्र केशान् सम्यक् बद्ध्वा इति। केशान् संयम्य भाविनी। भाविनी इत्युक्ते शुद्धा इत्यर्थः, परिशुद्धा। पतिमुत्थापयामास। पतिम् उत्थापितवती। उत्थापयामास इति लिट्लकारः। उत्थापितवती इत्यर्थः। बाहुभ्यां परिगृह्य वै। बाहुभ्यां तं गृहीत्वा तम् उत्थापितवती। उत्थाय सत्यवांश्चापि प्रमृज्याङ्गानि पाणिना सर्वादिशः समालोक्य कठिने दृष्टिमादधे। उत्थाय सत्यवांश्चापि प्रमृज्य अंगानि पाणिना। पाणिना अंगानि प्रमृज्य। सत्यवान् अपि उत्थाय पाणिना अंगानि प्रमृज्य हस्तेन शरीरं प्रमृज्य। प्रमृज्य इत्युक्ते मार्जयित्वा इत्युक्ते शुद्धीकृत्य सर्वाः दिशः समालोक्य। सर्वाः अपि दिशः दृष्ट्वा सर्वासु दिक्षु दृष्टिं प्रसार्य कठिने दृष्टिमादधे। कठिने कठिने इत्युक्ते तत्र कष्टकरे वने दृष्टिम् आदधे। दृष्टिं प्रसारितवान्। तामुवाचाथ सावित्री श्वः फलानि हरिष्यसि योगक्षेमार्थमेतन्ते नेष्यामि परशुं स्वहम्। तामुवाच अथ सावित्री श्वः फलानि हरिष्यसि। इदानीं फलानि वृक्षात् पातितानि बहूनि फलानि सन्ति। वृक्षात् स्वीकृतानि बहूनि फलानि सन्ति। तानि श्वः नेतुं शक्नुमः। फलानि श्वः हरामः। तर्हि इदानीं किं? योगक्षेमार्थमेतं ते नेष्यामि परशुं त्वहम्। तव योगक्षेमार्थम् आत्मरक्षणार्थं तव परशुं नेष्यामि इत्युक्ते परशुम् अहं स्वीकृतवती इति। कृत्वा कठिनभारं सा वृक्षशाखावलम्बिनं गृहीत्वा परशुं भर्तुः सकाशे पुनरागमत्। कृत्वा कठिनभारं सा वृक्षशाखावलम्बिनं। वृक्षशाखावलम्बिनं कठिनभारं सा कृत्वा। किं तत् परशुः? कठिनभारः इत्युक्ते तत्र महाभारयुक्तम् इति। अधिकभारयुक्तं तं परशुं गृहीत्वा
कृत्वा कठिनभारं सा वृक्षशाखावलम्बिनं गृहीत्वा परशुम्। सः परशुः वृक्षशाखावलम्बी आसीत्। इत्युक्ते वृक्षस्य शाखायां लम्बितमासीत्, लम्बितः आसीत् परशुः। लम्बितम् इत्युक्ते तत्र हेङ्ग् इति, इत्युक्ते तत्र तत्र शाखायां तत् परशुः स्थापितः आसीत्। तथा स्थापितं तं परशुं गृहीत्वा भर्तुः सकाशे पुनः आगमत्। भर्तुः समीपं पुनः आगतवती। वामे स्कन्धे त्वता वामोरूर्भर्तुर्बाहुं निवेश्य च दक्षिणेन परिष्वज्य जगामगजगामिनी। वामे स्कन्धे तु वामोरूः भर्तुर्बाहुं निवेश्य च। तत्र वामोरूः इति तस्याः विशेषणम्। तत्र वामोरूः इत्यस्य अर्थः दत्तः व्याख्याने। वामः ऊरुः यस्याः सा, अथवा वामे ऊरू यस्याः सा इति। वामोरूः इति ऊकारान्तशब्दः इदानीं प्राप्तः। वामोरूः सा वामे स्कन्धे भर्तुः बाहुं निवेश्य, वामे स्कन्धे सत्यवतः बाहुं स्थापयित्वा दक्षिणेन परिष्वज्य, दक्षिणेन हस्तेन तं परिष्वज्य इत्युक्ते तं गृहीत्वा, दृढं गृहीत्वा जगाम गजगामिनी। गजगामिनी सा, गजगामिनी इत्युक्ते गजः इव मन्दं या गच्छति सा गजगामिनी। सा जगाम। एवं रीत्या भर्तारं नीत्वा सा गतवती। सत्यवान् उवाच अभ्यासगमनाद्भीरुपन्थानो विदिता मम वृक्षान्तरालोकितया ज्योत्स्नया चापि लक्षये। अभ्यासगमनात्, अभ्यासः इति शब्दस्य वस्तुतः पुनः पुनः इत्यर्थः। वारं वारं, पुनः पुनः इति। अतः अभ्यासगमनम् इत्यस्य पुनः पुनः गमनम् इति। अभ्यासगमनात् इत्युक्ते पुनः पुनः वनं प्रत्यहं पूर्वम् आगतवान् इति कारणेन हे भीरु। भीरुः इत्युक्ते यः बिभेति सः भीरुः, यस्य भीतिः अस्ति सः भीरुः इति भीरु इत्यत्र सम्बोधनं करोति। हे भीरु, पन्थानो विदिताः मम, एते पन्थानः मया विदिताः, एते मार्गाः मया ज्ञाताः। वृक्षान्तरालोकितया ज्योत्स्नया चापि लक्षये। वृक्षान्तरालोकितया, तत्र वृक्षाणां तत्र मध्ये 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 तत्र ज्योत्स्नापि आगत्य पतति भूमौ। इत्युक्ते चन्द्रस्य प्रकाशः अपि अस्ति। ज्योत्स्ना इत्युक्ते चन्द्रिका, चन्द्रस्य प्रकाशः, मून्लैट्, तदपि इदानीम् अस्ति। इत्युक्ते अत्र रात्रिः अस्ति, अन्धकारोऽप्यस्ति चेदपि तत्र वृक्षाणां मध्यभागात् उपरिष्टात् ज्योत्स्नापि पतति। तया ज्योत्स्नयापि अहं किञ्चित् किञ्चित् मार्गं द्रष्टुं शक्नोमि इति वदति। ज्योत्स्नया चापि लक्षये वृक्षान्तरालोकितया। तत्र वृक्षाणां मध्यभागेन या ज्योत्स्ना दृश्यते, अथवा या ज्योत्स्ना तत्र ततः पतति, भूमौ पतति, तया अहं द्रष्टुं शक्नोमि। लक्षये, लक्षये इत्युक्ते अहं ज्ञातुं शक्नोमि, अभिज्ञातुं शक्नोमि, मार्गम् अवगन्तुं शक्नोमि। आगतौ स्वः पथायेन फलान्यवचितानि च यथा आगतं शुभे गच्छ पन्थानं मा विचारय। आगतौ स्वः पथायेन,
येन पथेन आवाम् आगतौ स्वः फलान्यवचितानि च। येन पथा आगत्य, पथा इत्युक्ते मार्गेण, तत्र पथिन् इति शब्दः खलु। पन्थाः पन्थानौ पन्थानः, पन्थानं पन्थानौ पथः, पथा पथिभ्यां पथिभिः। एवं पथा इति तृतीया विभक्तौ एकवचनान्तं रूपम्। येन पथा आवाम् आगतौ स्वः, तथा आगत्य आवाभ्यां फलानि अवचितानि। फलानि वृक्षात् फलानि त्रोटितानि, उत्पाटितानि। यथागतं शुभे गच्छ, पन्थानं मा विचारय। यथा आगतं तथा गच्छ इति। हे शुभे, यथा आगतं तथा गच्छ। येन मार्गेण आगतम् आवाभ्यां तेनैव मार्गेण इदानीं गच्छ, तन्नाम आवां गच्छावः। पन्थानं मा विचारय इत्युक्ते, पन्थानम् इत्युक्ते मार्गम् इति। मार्गं मा विचारय इत्युक्ते मार्गस्य विषये चिन्तां मा करोतु इति। मा विचारय इत्युक्ते तत्र मार्गविषये चिन्तां मा करोतु। आवां मार्गभ्रष्टौ भवावः इत्येवं चिन्तां मा करोतु इति। पलाशखण्डे चैतस्मिन् पन्था व्यावर्तते द्विधा, तस्योत्तरेण यः पन्थास्तेन गच्छत्वरस्व च। इदानीं सः मार्गं वदन् अस्ति सत्यवान्। पलाशखण्डे च एतस्मिन्, अत्र पलाशखण्डः, पलाशखण्डः इत्युक्ते तत्र व्याख्याने दत्तं पलाशवृक्षाः यत्र सन्ति तादृशः प्रदेशः इत्युक्ते यत्र अधिकप्रमाणेन पलाशवृक्षाः सन्ति सः प्रदेशः पलाशखण्डः इति। अस्मिन् पलाशखण्डे पन्थाः द्विधा व्यावर्तते इत्युक्ते, द्विधा व्यावर्तते इत्युक्ते तत्र मार्गद्वयं भवति। द्विधा मार्गः गच्छति इतः। तस्योत्तरेण यः पन्थाः तेन गच्छत्वरस्व च। तस्य उत्तरेण यः पन्थाः, एकं दक्षिणतः अपरम् उत्तरतः इत्येवं रीत्या मार्गः गच्छति। तत्र उत्तरेण यः मार्गः गच्छति, यः पन्थाः गच्छति, तेन गच्छ त्वरस्व च। त्वरस्व इत्युक्ते शीघ्रं गच्छ इति। स्वस्थोऽस्मि बलवानस्मि दिदृक्षुः पितरावुभौ। अहं स्वस्थः अस्मि, बलवान् अस्मि, पुनः उभौ अपि पितरौ इत्युक्ते मातरं पितरं च दिदृक्षुः, द्रष्टुम् इच्छुः अपि अस्मि। द्रष्टुम् इच्छुः दिदृक्षुः इति। मातापितरौ अपि द्रष्टुम् इच्छामि, अतः शीघ्रं गच्छावः इति। मार्कण्डेय उवाच ब्रुवन्नेवं स्वरायुक्तः सम्प्रायादाश्रमं प्रति। एवं ब्रुवन् त्वरायुक्तः, त्वरायुक्तः इत्युक्ते त्वरमाणः, त्वरां कुर्वन्, एवं वदन्नेव सम्प्रायात्। सम्प्रायाद् इत्युक्ते गतवन्तौ इति। सम्प्रायाद् आश्रमं प्रति, सम्प्रायाद् इति एकवचने अस्ति, इत्युक्ते गतवान् इति। प्रायात्, तत्र याति इति यत् क्रियापदमस्ति तत्र सं प्र इति उपसर्गद्वयम्। सं प्र अयात्, अयात् इति तत्र याति इत्यस्य लङ् लकाररूपम्। सं प्र अयात् सम्प्रायात्, अतः तत्र सं प्र इति उपसर्गद्वयमस्ति। आश्रमं प्रति गतं ताभ्याम् इति। इदानीं तौ आश्रमं प्राप्तवन्तौ। अत्र एषः अध्यायः समाप्तः। अग्रे अग्रिमः अध्यायः। इदानीं मार्कण्डेयः वदति, एतस्मिन्नेव काले तु द्युमत्सेनो महाबलः लब्धचक्षुः प्रसन्नायां दृष्ट्यां सर्वं ददर्शः। द्युमत्सेनः एतस्मिन्नेव काले लब्धचक्षुः, सः चक्षुः प्राप्तवान्, नेत्रं प्राप्तवान्। प्रसन्नायां दृष्ट्यां सर्वं ददर्श,
तस्य दृष्टिः अपि प्रसन्ना आसीत्। तस्यां दृष्ट्यां सः सर्वमपि ददर्श इत्युक्ते सः द्रष्टुं शक्तवान्। कः? जुमत्सेनः इत्युक्ते सत्यवतः पिता। ससर्वान् आश्रमान् गत्वा शैब्यया सह भार्यया पुत्रहेतोः परामार्तिं जगाम भरतर्षभ। इदानीं सः सर्वान् आश्रमान् गत्वा, सर्वान् आश्रमान् इत्युक्ते आश्रमे विद्यमान तत्र आश्रमे यानि गृहाणि सन्ति तानि सर्वाण्यपि गत्वा शैब्यया सह भार्यया शैब्यया सह भार्यया, तत्र शैब्य इत्युक्ते शैब्यदेशस्य राजकुमारी अथवा राजकुमारी इति पूर्वमासीत्, इदानीं वृद्धा खलु। इत्युक्ते शैब्यदेशात् आगता, शैब्यदेशे उत्पन्ना, शैब्यदेशे जाता, सा एव शैब्या इति। सः तया भार्यया सह पुत्रहेतोः परामार्तिं जगाम। हे भरतर्षभ, सः पुत्रहेतोः पराम् आर्तिं जगाम। आर्तिः इत्युक्ते दुःखं, कष्टं। पुत्रहेतोः, पुत्रस्य कृते सः महत् दुःखम् अनुभूतवान्। इत्युक्ते पुत्रम् अदृष्ट्वा सः महत् दुःखम् अनुभूतवान्। ताव आश्रमान् नदीश्चैव वनानि च सरांसि च तस्यां निशि विचिन्वन्तौ दम्पती परिजग्मतुः। तौ आश्रमान् नदीश्चैव वनानि च सरांसि च। आश्रमान् गत्वा, नदीः गत्वा, वनानि गत्वा, सरांसि गत्वा तस्यां निशि विचिन्वन्तौ। विचिन्वन्तौ इत्युक्ते अन्वेषणं कुर्वन्तौ। तस्यां रात्रिकाले अन्वेषणं कुर्वन्तौ दम्पती परिजग्मतुः। तौ दम्पती परिजग्मतुः। परिजग्मतुः इत्युक्ते अटितवन्तौ इति। परिगच्छति इत्युक्ते अटति, परितः गच्छति, परिगच्छति इत्युक्ते अटति इति। लिट्लकाररूपं परिजग्मतुः इति। परिजगाम, परिजग्मतुः, परिजग्मुः। तत्र यत् सत्यवतः सावित्र्याश्च अन्वेषणं कुर्वन्तौ तौ सर्वत्रापि अटितुम् आरब्धवन्तौ। श्रुत्वा शब्दं तु यं कञ्चित् उन्मुखौ सुतशङ्कया सावित्री सहितोऽभ्येति सत्यवानित्यभाषताम्। श्रुत्वा शब्दं तु यं कञ्चित् उन्मुखौ सुतशङ्कया। एतत्तु सामान्यस्वभावः अत्र उक्तः। यः कोऽपि एवमेव कुर्यात्। श्रुत्वा शब्दं तु यं कञ्चिदपि शब्दं श्रुत्वा, कुत्रचित् यः कोऽपि शब्दः भवतु, सुतशङ्कया उन्मुखौ भूत्वा, इदानीं पुत्रः एव आगतः स्यादिति उन्मुखौ इत्युक्ते तत्र दृष्टिम् उन्नीय, मुखम् उन्नीय तद्दिशि दृष्ट्वा सावित्री सहितः अभ्येति सत्यवान् इत्यभाषताम्। सावित्र्या सह सत्यवान् आगच्छन् अस्ति इति एवम् अभाषताम् इति परस्परम् एवं तौ भाषमाणौ आस्ताम्। भिन्नैश्च परुषैः पादैः सव्रणैः शोणितोक्षितैः शुककण्टकविद्धाङ्गौ उन्मत्ताविव धावतः। भिन्नैश्च परुषैः पादैः, भिन्नाः पादाः, भिन्नाः इत्युक्ते पादानां भेदनं जातं। भेदनम् इत्युक्ते तत्र कण्टकादिभिः किं तत्र पियर्स् इति वदन्ति खलु आङ्ग्लभाषायां, तथा जातं। पादः कण्टकादिभिः भिन्नः। पुनः पादः कीदृशः? परुषः। परुषः इत्युक्ते अतीव दृढः इत्युक्ते तत्र तौ सर्वदापि पादरक्षां विना अटनं कुरुतः इति कारणेन तत्र पादः अतीव परुषः सञ्जातः। तादृशैः परुषैः पादैः इतस्ततः
तत्र धावन्तौ आस्ताम् इति। पादाः कीदृशाः आसन्? सव्रणाः, व्रणसहिताः। तत्र पादे बहवः व्रणाः सञ्जाताः, बहूनि क्षतानि सञ्जातानि। शोणितोक्षितैः, शोणितेन उक्षितम् इत्युक्ते रक्तेन आर्द्रम्, उक्षितम् इत्युक्ते आर्द्रम्, रक्तेन शोणितम् इत्युक्ते रक्तम्। एवञ्च शोणितेन उक्षितैः रक्तेन आर्द्रैः पादैः कुशकण्टकविद्धाङ्गौ, कुशः इत्युक्ते दर्भः, दर्भः अतीव, तस्य अग्रभागः अतीव निशितः भवति। अपि च अन्यानि कण्टकान्यपि भवन्ति। एवञ्च कुशैः तथैव कण्टकैः च विद्धाङ्गौ, तेषाम् अङ्गेषु अपि वेधः इत्युक्ते पुनः तत्र व्रणः सञ्जातः। वेधनम् इत्यस्यापि सयवर्थः पियर्स् इति। उन्मत्ताविव धावतः, धावतः तौ तत्र सत्यवतः अन्वेषणं कुर्वन्तौ आस्ताम्। ततोऽभिसृत्य तैर्विप्रैः सर्वैराश्रमवासिभिः परिवार्य समाश्वास्य तावानीतौ स्वमाश्रमम्। एवं धावन्तौ तौ तैः विप्रैः अभिसृत्य, तत्र विद्यमानाः विप्राः तौ अभिसृत्य इत्युक्ते तयोः समीपं गत्वा, तैः विप्रैः सर्वैः आश्रमवासिभिः, तत्र आश्रमे वासं कुर्वद्भिः सर्वैः विप्रैः परिवार्य, परिवार्य इत्युक्ते परितः सर्वे मिलित्वा, सर्वे आगत्य तौ परितः सर्वेपि स्थित्वा तौ समाश्वास्य, तयोः समाधानं कृत्वा तौ स्वम् आश्रमम् आनीतौ इत्युक्ते तैः विप्रैः एतौ दम्पती आश्रमं प्रति आनीतौ। अग्रे एतदेव प्रकरणम् अनुवर्तते। अस्तु, श्लोकचतुष्टयं पठामः। तत्र भार्या सहायः सन् वृतो वृद्धैस्तपोधनैः आश्वासितोऽपि चित्रार्थैः पूर्वराज्ञां कथाश्रयैः। ततस्तौ पुनराश्वस्तौ वृद्धौ पुत्रदिदृक्षया बाल्यवृत्तानि पुत्रस्य स्मरन्तौ भृशदुःखितौ। सामान्यतः एतादृशसन्दर्भेषु पितरौ यत् कुरुतः तदेव इदानीम् एतौ अपि कृतवन्तौ। तत्र भार्यासहायः सः, भार्यासहायः इत्युक्ते भार्या एव सहायः अथवा भार्या एव सहाया यस्य सः भार्यासहायः, accompanied by his wife इति। भार्यासहायः सः तपोधनैः वृद्धैः वृतः, तपोधनैः परिवृतः सः आश्वासितोऽपि चित्रार्थैः पूर्वराज्ञां कथाश्रयैः। आश्वासितोऽपि, तौ एतस्य आश्वासनं कृतवन्तौ, समाधानं कृतवन्तौ, तथापि इत्युक्ते अवश्यं सः आगमिष्यति इति उक्तं चेदपि पूर्वराज्ञां कथाश्रयैः चित्रार्थैः इत्युक्ते पूर्वम् एवं सञ्जातमासीत्, एतस्य राज्ञः एवं सञ्जातं, तस्य राज्ञः एवं सञ्जातम् इति अन्येषां राज्ञां कथां श्रावयितुम् आरब्धवान्। ततस्तौ पुनराश्वस्तौ वृद्धौ पुत्रदिदृक्षया बाल्यवृत्तानि पुत्रस्य स्मरन्तौ भृशदुःखितौ।
ततः तौ पुनराश्वस्तौ वृद्धौ पुनः एते विप्राः तत्र विद्यमानाः विप्राः एतयोः वृद्धयोः आश्वासनं कर्तुं प्रयत्नं कृतवन्तौ, तथापि पुत्रदिदृक्षया पुत्रं द्रष्टुमिच्छया पुत्रस्य बाल्यवृत्तानि स्मरन्तौ तौ भृशदुःखितौ तौ पुत्रस्य बाल्यवृत्तानि स्मरन्तौ बाल्ये सत्यवता किं किं कृतम् इत्येतत् सर्वं स्मर्तुम् आरब्धवन्तौ।